उपविष्टौ कथः काश्चिच्चक्रतुर्वस्य पार्थिवौ। राजोवाच भगवंस्त्वामहं प्रष्टुमिच्छाम्येकं वदस्व तत्। दुःखाय यन्मे मनसः स्वच्चित्ताय ततां विना। मम त्वं गतराज्यस्य राज्याङ्गीष्वखिलेष्वपि। जानतोऽपि यथाज्ञस्य किमेतन्मुनिसत्तमम्। अयं च निकृतः पुत्रैर्दार्यैर्भृत्यैस्तथोज्झितः। स्वजनेन च सन्त्यक्तस्तेषु हार्दि तथाप्यते। एवमेष तथाहं च द्वावप्यन्त्यन्तदुःखितौ। दृष्टदोषेऽपि विषये मम त्वाकृष्टमानसौ। तत्किमेतन्महाभाग यन्मोहो ज्ञानिनोरपि। ममास्य च भवत्येषा विवेकान्धस्य मूढता। ऋषिरुवाच ज्ञानमस्ते समस्तस्य जन्तुर्विषयगोचरे। विषयश्च महाभाग याति चैवं पृथक् पृथक्। दिवान्धाः प्राणिनः केचिद् रात्रावन्धास्तथा परे। केचिद्दिवा तथा रात्रौ प्राणिनस्तुल्यदृष्टयः। ज्ञानिनो मनुजः सत्यं किं तु तेन हि केवलम्। यतो हि ज्ञानिनः सर्वै पशुपक्षी मृगादयः। ज्ञानं च तन्मनुष्याणां यत्तेषां मृगपक्षिणां। मनुष्याणां च यत्तेषां तुल्यमन्यतथोभयोः। ज्ञानेऽपि सति पश्यैतान् पतङ्गाङ्क्षान् वचञ्चुषुः।